संक्रमण संस्कृत संक्रमण सङ्क्रमण వందే సంస్కృతమాతరం సర్వే సుప్రభాతం స్వస్తి శ్రీ శార్వరి శావరి పుష్యబహుళ పంచమ్యా మంగళవాసరూకొత్తర దిస్రవర్షి ఫిబ్రవరి ద్వితీయ భవతాం సర్వేషాం హార్దం స్వాగతం ఇయం సంస్కృత భారతి తెలంగాణ సంప్రతి వార్త శూయ ప్రవాచికా శ్రీమతి నిట్టల

ह्यः भारतस्य आर्थिकशाखामन्त्री श्रीमती निर्मला सीतारामन महोदया अस्य वर्षस्य अर्थसङ्कल्पविवरणानि ह्यः प्राकटयत् तेषु विशेषाः एवं सन्ति आरोग्यसंरक्षणार्थं द्विलक्षकोटिरूप्यकाणि जल् जीवन् मिशन् निमित्तं सप्ताशीतिसहस्राधिकद्विलक्षकोटिरूप्यकाणि करोना निवारकसूचिकानां निमित्तं चतुश्शताधिकपञ्चत्रिंशत्सहस्रकोटिरूप्यकाणि सर्वकारीयवित्तकोषानां निमित्तं विंशतिसहस्रकोटिरूप्यकाणि कृषकरङ्गाय एकशताधिकपञ्चसप्ततिसहस्रकोटिरूप्यकाणि वन् नेषन् वन् रेशन् प्रपत्रकेन प्रायः नवषष्टिकोटिजनेभ्यः लाभः करोना विपदः अस्मान् केवलं भारतदेशः एव संरक्षितुं शक्नोति इति प्रपञ्चे विद्यमानाः बहवः विदेशाः विश्वसन्ति तस्मात् भारतदेशः अग्रिम अग्रिममार्च् मासाभ्यन्तरे षोडशकोटिकरोनानिवारकसूचिकाः प्रायः इतोपि षष्टिदेशेभ्यः सम्प्रेषणाय केन्द्रसर्वकारः विचिन्तयति नूतनतया प्रावेशितविद्याविधानं सानुकूलतां प्राप्नोति इति ह्यः आर्थिकमन्त्री श्रीमती निर्मलासीतारामन् महोदया अकथयत्

ఇంటర్ ప్రాయోగిక పరీక్షా మార్చ్ మాసత్నా థియోరీ పరీక్షా మే మాస పంచమదికా ప్రారం ప్రాయోగికపాఠ్యాంశేషు త్రింశత్ ప్రతిశత పాఠ్యాంశాన్ న్యూనీకృతవంత విద్యాశాఖా ప్రాటయత్ తెలంగాణ గురుకుల సంక్షేమ పాఠశాల పఠ్యమానాయ ప్రత్యేకస్మై విద్యాథిని

तेलङ्गाणायां ह्यः सर्वविद्यालयाः प्रारब्धाः आसन् प्रथमदिने केवलं षष्टिप्रतिशतं विद्यार्थिनः एव पाठशालासु उपस्थिताः आसन् इति सविता इन्द्रारेड्डिमहोदया उक्त्वा अग्रे शतप्रतिशतं विद्यार्थिनः उपस्थिताः भवितुमर्हन्ति इति च भावयामि इत्यपि अकथयत् सप्ततिप्रतिशतं पाठ्यांशान् केवलं त्रिषु मासेषु एव शिक्षकाः छात्रेभ्यः इति च समसूचयत् इति वार्ताः अद्यतनं सुभाषितम् नित्यान्नदाता निरताग्निहोत्री वेदान्तविन्माससहस्रजीवी परोपकारी च पतिव्रता च षड्जीवलोके मम वन्दनीयाः भावः नित्यान्नदाता निरताग्निहोत्री वेदान्तवित् సహస్రమాసజీవీ పరోపకారి పతివ్రత ఏతే షడ్జనా అని మన వందనీయా సార్ అసలు శా ప్రభా నూతన వాత పునర్మేష్యా తావర్యంతం మంగళం ధన్యవాద సంస్కృతే సంభాషణం కీవన పరివర్తనం క